अथ श्रीधन्वन्तरि स्तोत्रम्। ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम्। ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम्। ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम्। ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम्। ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम्। ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम्। ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम्। ॐ शङ्खं चक्रं जलौकां
दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलोकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलोकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलोकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलोकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलोकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलोकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलोकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः
सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम् ॐ शङ्खं चक्रं जलौकां दधदमृतघटं चारुदूर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन्मौलिमम्भोजनेत्रम् कालाम्भोदोज्ज्वलाङ्गं कटितटविलसच्चारुपीतां वराढ्यम् वन्दे धनवन्तरिं तं निखिलगदवनप्रौढदावाग्निनीलम्